सदैव देवो भगवान् प्रतीक्षतां कलेवरं यावदिदं हिनोम्यहं प्रसन्नहासारुणलोचनोन्नसन् मुखाम्बुजोध्यानपतश्चतुर्भुजम् इति मतिरुपकल्पिता वितृष्णा भगवति सात्वतपुङ्गवे विभूनि स्वसुखमुपगते क्वचिद् विहर्तुं प्रकृतिमुपीयुषि यद्भव प्रवाह। त्रिभुवनकमलं तमालवर्णं रविकरगौरवराम्बरं दधाने वपुरलककुलावृताननाब्जं विजयसखेरतिरस्तु मे नवध्या। युधितुर्गर्जो विधूम्रविश्वकचलुलितसमवार्यलङ्कृतास्ये मम निशितशरैर्विभिद्यमाना त्वचि विलसत्कवचेस्तु कृष्ण आत्मा। स्वपदि सखि वचो निशाम्य मध्ये निजपरयोर्परयोरथं निवेश्य स्थितवती परिसैनिकायुरक्षणा हृतवती पार्थ सखेरतिर्ममस्तु। व्यवहित प्रथना मुखं निरीक्ष्य स्वजनवधात् विमुखस्य दोषबुद्ध्या कुमतिमहर्दात्मविद्यया यश्चरणरति परमस्य तस्य मेस्तु। स्वनिगममपहाय मत्प्रतिज्ञामृतमधिगतुमवाप्नुतो रथस्थ रथरथ चरणो भयाचलद्गुरुर्हरिव गन्तुमिमं गतोत्तरीयो स्थितिविशिखहतो विशीर्णदंस क्षतज परिप्लुत आततायिनो मे प्रसभमपि ससार मद्वदार्थं स भवतु मे भगवान् गतिर्मुकुन्द। विजयरथकुटुम्ब आततो ते धृतहैरस्मिनि तच्छिये क्षणीये भगवती रतिरस्तु मे मुमूर्षो यं हि निरीक्षहतागता स्वरूपम्। ललितगतिविलासवल्गुहास प्रणयनिरीक्षणकल्पितोरुमानाः कृतमनुगतवत्य उन्मदान्धा प्रकृतिमगन किल यस्य गोपवद्भो मुनिगणनपवर्यसङ्कुलेन्तो सदसि युधिष्ठिरराजसूयेषाम् अर्हणमुपेदये मम दिशि गोचर एष आविरात्मा। तमिममहमजां शरीरभाजां हृदि हृदिशतमात्मकल्पितानां प्रतिदशमिव नैकधार्कमेकं समधिगतोऽस्मि विदूदवेदमोहो। इति मतिरुपकल्पिता वितृष्णा भगवति सात्वतपुङ्गवे विभूम्नि स्वसुखमुपगते क्वचिद् विहर्तुं प्रकृतिमुपीयुषि यद्भव प्रवाह। सदैव देवो भगवान् प्रतीक्षतां कलेवरं यावदिदं हिनोम्यहं प्रसन्नहासारुणलोचनोन्नसन् मुखाम्बुजोध्यानपतश्चतुर्भुजम् इति मतिरुपकल्पिता वितृष्णा भगवति सात्वतपुङ्गवे विभूनि स्वसुखमुपगते क्वचिद् विहर्तुं प्रकृतिमुपीयुषि यद्भव प्रवाह। त्रिभुवनकमलं तमालवर्णं रविकरगौरवराम्बरं दधाने वपुरलककुलावृताननाब्जं विजयसखेरतिरस्तु मे नवध्या। युधितुर्गर्जो विधूम्रविश्वकचलुलितसमवार्यलङ्कृतास्ये मम निशितशरैर्विभिद्यमाना त्वचि विलसत्कवचेस्तु कृष्ण आत्मा। स्वपदि सखि वचो निशाम्य मध्ये निज परयोर्परयोरतां निवेश्य स्थितवती परिसैनिकायुरक्षणा हितवती पार्थ सखेरतिर्ममस्तु। व्यवहित प्रथना मुखं निरीक्ष्य स्वजनवधात् विमुखस्य दोषबुद्ध्या कुमतिमहर्दात्मविद्यया यश्चरणरति परमस्य तस्य मेस्तु। स्वनिगममपहाय मत्प्रतिज्ञामृतमधिगतुमवाप्नुतो रथस्थ धतरथ चरणो भयाचलद्गुरुर्हररिव गन्तुमिमं गतोत्तरीयो। क्षितिविशिखहतो विशीर्णदंश क्षतज परिप्लुत आततायिनो मे प्रसभमपि ससार मद्वदातं स भवतु मे भगवान् गतिर्मुकुन्द। विजयरथकुटुम्ब आततो ते धृतहयरश्मिनि तच्छिये क्षणीये भगवती रतिरस्तु मे मुमूर्षो यं हि निरीक्षहतागता स्वरूपम्। ललितगतिविलासवल्गुहासा प्रणयनिरीक्षणकल्पितोरुमानाः कृतमनुगतवत्य उन्मदान्धा प्रकृतिमगन किल यस्य गोपवद्भो। मुनिगणनपवर्यसङ्कुलेन्तो सदसि युधिष्ठिरराजसूय येषाम् अर्हणमुपेदयीक्षणीयो मम दिशि गोचर एष आविरात्मा। तमिममहमजां शरीरभाजां हृदि हृदि दिशतमात्मकल्पितानां प्रतिदशमिव नैकधार्कमेकं समधिगतोऽस्मि विदुदवेदमोहो। इति मतिरुपकल्पिता वितृष्णा भगवति सात्वतपुङ्गवे विभुम्नि स्वसुखमुपगते क्वचिद् विहर्तुं प्रकृतिमुपीयुषि यद्भव प्रवाह। सदैव देवो भगवान् प्रतीक्षतां कलेवरं यावदिदं हिनोम्यहं प्रसन्नहासारुणलोचनोन्नसन् मुखाम्बुजोध्यानपतश्चतुर्भुजम्। इति मतिरुपकल्पिता वितृष्णा भगवति सात्वतपुङ्गवे विभुनि स्वसुखमुपगते क्वचिद् विहर्तुं प्रकृतिमुपीयुषि यद्भव प्रवाह। त्रिभुवनकमलं तमालवर्णं रविकरगौरवराम्बरं दधाने वपुरलककुलावृताननाब्जं विजयसखेरतिरस्तु मे नवध्या। युधितुर्गर्जो विधूम्रविश्वकचलुलितसमवार्यलङ्कृतास्ये मम निशितशरैर्विभिद्यमाना त्वचि विलसत्कवचेस्तु कृष्ण आत्मा। स्वपदि सखि वचो निशाम्य मध्ये निज परयोर्परयोरतां निवेश्य स्थितवती परिसैनिकायुरक्षणा हितवती पार्थ सखेरतिर्ममस्तु। व्यवहित प्रथना मुखं निरीक्ष्य स्वजनवधात् विमुखस्य दोषबुद्ध्या कुमतिमहर्दात्मविद्यया यश्चरणरति परमस्य तस्य मेस्तु। स्वनिगममपहाय मत्प्रतिज्ञामृतमधिगतुमवाप्नुतो रथस्थ धतरथ चरणो भयाचलद्गुरुर्हररिव गन्तुमिमं गतोत्तरीयो। क्षितिविशिखहतो विशीर्णदंश क्षतज परिप्लुत आततायिनो मे प्रसभमपि ससार मद्वदातं स भवतु मे भगवान् गतिर्मुकुन्द। विजयरथकुटुम्ब आततो ते धृतहयरश्मिनि तच्छिये क्षणीये। भगवति रतिरस्तु मे मुमूर्षोऽयं हि निरीक्षहतागता स्वरूपम्। ललित गति विलास वल गुहासा प्रणय निरीक्षण कल्पितो रुमानाः कृतमनुगतवत्य उन्मदान्धा प्रकृतिमगन किल यस्य गोपवद्भो मुनिगणनपवर्य संकुलेन्तो सदसि युधिष्ठिर राजसूय येषाम् अर्हणमुपेदीक्षणीयो मम दिशि गोचर एष आविरात्मा। तमिममहमजां शरीरभाजां हृदि निर्दिशतमात्मकल्पितानां प्रतिदशमिव नैकधार्कमेकं समधिगतोऽस्मि विदोदवेदमोहो। इति मतिरुपकल्पिता वितृष्णा भगवति सात्वतपुङ्गवे विभुम्नि स्वसुखमुपगते क्वचिद् विहर्तुं प्रकृतिमुपीयुषि यद्भव प्रवाह। सदैव देवो भगवान् प्रतीक्षतां कलेवरं यावदिदं हिनोम्यहं प्रसन्नहासारुणलोचनोन्नसन् मुखाम्बुजोध्यानपतश्चतुर्भुजम्। इति मतिरुपकल्पिता वितृष्णा भगवति सात्वतपुङ्गवे विभुम्नि स्वसुखमुपगते क्वचिद् विहर्तुं प्रकृतिमुपीयुषि यद्भव प्रवाह। त्रिभुवनकमलं तमालवर्णं रविकरगौरवराम्बरं दधाने वपुरलककुलावृताननाब्जं विजयसखेरतिरस्तु मे नवध्या। युधितुर्गर्जो विधूम्रविश्वकचलुलितसमवार्यलङ्कृतास्ये मम निशितशरैर्विभिद्यमाना त्वचि विलसत्कवचेस्तु कृष्ण आत्मा। स्वपदि सखि वचो निशाम्य मध्ये निजपरयोर्परयोरथं निवेश्य स्थितवती परिसैनिकायुरक्षणा हितवती पार्थ सखेरतिर्ममस्तु। व्यवहित प्रथना मुखं निरीक्ष्य स्वजनवधाद्विमुखस्य दोषबुद्ध्या कुमतिमहर्दात्मविद्यया यश्चरणरति परमस्य तस्य मेस्तु। स्वनिगममपहाय मत्प्रतिज्ञामृतमधिगतुमवाप्नुतो रथस्थ धतरथ चरणो भयाचलद्गुरुर्हरिव गन्तुमिमं गतोत्तरीयो। क्षितिविशिखहतो विशीर्णदंश क्षतज परिप्लुत आततायिनो मे प्रसभमपि ससार मद्वदार्थं स भवतु मे भगवान् गतिर्मुकुन्द। विजयरथकुटुम्ब आततो ते धृतहयरश्मिनि तच्छिये क्षणीये भगवति रतिरस्तु मे मुमूर्षोऽयं हि निरीक्षहतागता स्वरूपम्। ललित गति विलास वल गुहासा प्रणय निरीक्षण कल्पितो रुमानाः कृतमनुगतवत्य उन्मदान्धा प्रकृतिमगन किल यस्य गोपवद्भो मुनिगणनपवर्य संकुलेन्तो सदसि युधिष्ठिर राजसूय येषाम् अर्हणमुपेदीक्षणीयो मम दिशि गोचर एष आविरात्मा। तमिममहमजां शरीरभाजां हृदि निर्दिशतमात्मकल्पितानां प्रतिदशमिव नैकधार्कमेकं समधिगतोऽस्मि विदोदवेदमोहो। इति मतिरुपकल्पिता वितृष्णा भगवति सात्वतपुङ्गवे विभुम्नि स्वसुखमुपगते क्वचिद् विहर्तुं प्रकृतिमुपीयुषि यद्भव प्रवाह। सदैव देवो भगवान् प्रतीक्षतां कलेवरं यावदिदं हिनोम्यहं प्रसन्नहासारुणलोचनोन्नसन् मुखाम्बुजोध्यानपतश्चतुर्भुजम् इति मतिरुपकल्पिता वितृष्णा भगवति सात्वतपुङ्गवे विभूनि स्वसुखमुपगते क्वचिद्विहर्तुं प्रकृतिमुपीयुषि यद्भव प्रवाह। त्रिभुवनकमलं तमालवर्णं रविकरगौरवराम्बरं दधाने वपुरलककुलावृताननाब्जं विजयसखेरतिरस्तु मे नवध्या। युधितुर्गर्जो विधूम्रविश्वकचलुलितसमवार्यलङ्कृतास्ये मम निशितशरैर्विभिद्यमाना त्वचि विलसत्कवचेस्तु कृष्ण आत्मा। स्वपदि सखि वचो निशाम्य मध्ये निजपरयोर्परयोरतां निवेश्य स्थितवती परिसैनिकायुरक्षणा हितवती पार्थ सखेरतिर्ममस्तु। व्यवहित प्रथना मुखं निरीक्ष्य स्वजनवधाद्विमुखस्य दोषबुद्ध्या कुमतिमहर्दात्मविद्यया यश्चरणरति परमस्य तस्य मेस्तु। स्वनिगममपहाय मत्प्रतिज्ञामृतमधिगतुमवाप्नुतो रथस्थ रथ चरणो भयाचलद्गुरुर्हरिव गन्तुमिमं गतोत्तरीय। स्थितिविशिखहतो विशीर्णदंस क्षतज परिप्लुत आततायिनो मे प्रसभमपि ससार मद्वदार्थं स भवतु मे भगवान् गतिर्मुकुन्द। विजयरथकुटुम्ब आततो ते धृतहयरश्मिनि तच्छिये क्षणीये भगवती रतिरस्तु मे मुमूर्षो यं हि निरीक्षहतागता स्वरूपम्। ललितगतिविलासवल्गुहास प्रणयनिरीक्षणकल्पितोरुमानाः कृतमनुगतवत्य उन्मदान्धा प्रकृतिमगन किल यस्य गोपवद्भो। मुनिगणनपवर्यसङ्कुलेन्तो सदसि युधिष्ठिरराजसूय येषाम् अर्हणमुपेदये मम दिशि गोचर एष आविरात्मा। तमिममहमजां शरीरभाजां हृदि हृदिशतमात्मकल्पितानां प्रतिदशमिव नैकधार्कमेकं समधिगतोऽस्मि विदुदवेदमोह। इति मतिरुपकल्पिता वितृष्णा भगवति सात्वतपुङ्गवे विभूम्नि स्वसुखमुपगते क्वचिद्विहर्तुं प्रकृतिमुपीयुषि यद्भव प्रवाह। सदैव देवो भगवान् प्रतीक्षतां कलेवरं यावदिदं हिनोम्यहं प्रसन्नहासारुणलोचनोन्नसन् मुखाम्बुजोध्यानपतश्चतुर्भुजम् इति मतिरुपकल्पिता वितृष्णा भगवति सात्वतपुङ्गवे विभूनि स्वसुखमुपगते क्वचिद्विहर्तुं प्रकृतिमुपीयुषि यद्भव प्रवाह। त्रिभुवनकमलं तमालवर्णं रविकरगौरवराम्बरं दधाने वपुरलककुलावृताननाब्जं विजयसखेरतिरस्तु मे नवध्या। युधितुर्गर्जो विधूम्रविश्वकचलुलितसमवार्यलङ्कृतास्ये मम निशितशरैर्विभिद्यमाना त्वचि विलसत्कवचेस्तु कृष्ण आत्मा। स्वपदि सखि वचो निशाम्य मध्ये निज परयोर्परयोरतां निवेश्य स्थितवती परिसैनिकायुरक्षणा हितवती पार्थ सखैरतिर्ममस्तु। व्यवहित प्रथना मुखं निरीक्ष स्वजनवधात् विमुखस्य दोषबुद्ध्या कुमति महर्दात्मविद्यया यश्चरणरति परमस्य तस्य मेस्तु। स्वनिगममपहाय मत्प्रतिज्ञामृतमधिगतुमवाप्नुतो रथस्थ रथ चरणो भयाचलद्गुरुर्हरिव गन्तुमिमं गतोत्तरीयो। स्थितिविशिखहतो विशीर्णदंस क्षतज परिप्लुत आततायिनो मे प्रसभमपि ससार मद्वदार्थं स भवतु मे भगवान् गतिर्मुकुन्द। विजयरथ कुटुम्ब आततो ते धृतहैरस्मिनि तच्छिये क्षणीये भगवती रतिरस्तु मे मुमूर्षो यं हि निरीक्षहतागता स्वरूपम्। ललितगतिविलासवल्गुहास प्रणयनिरीक्षणकल्पितोरुमानाः कृतमनुगतवत्य उन्मदान्धा प्रकृतिमगन किल यस्य गोपवद्भो। मुनिगणनपवर्यसङ्कुलेन्तो सदसि युधिष्ठिरराजसूय येषाम् अर्हणमुपेदये क्षणीयो मम दिशि गोचर एष आविरात्मा। तमिममहमजां शरीरभाजां हृदि हृदि प्रतिदशमिव नैकधार्कमेकं समधिगतोऽस्मि विदुधवेदमोहो। इति मतिरुपकल्पिता वितृष्णा भगवति सात्वतपुङ्गवे विभुम्नि स्वसुखमुपगते क्वचिद् विहर्तुं प्रकृतिमुपीयुषि यद्भव प्रवाह।